श्रीबगलाप्रत्यङ्गिरा कवचम् अथ विनियोगः अस्य श्रीबगला प्रत्यङ्गिरामन्त्रस्य नारद ऋषिः छन्दः प्रत्यङ्गिरा देवता ह्लीं बीजम् हुं शक्तिः ह्रीं कीलकं ह्लीं लीं ह्लीं ह्लीं प्रत्यङ्गिरा मम शत्रुविनाशे विनियोगः ॐ प्रत्यङ्गिरायै नमः प्रत्यङ्गिरे सकलकामान् साधय मम रक्षां कुरु कुरु सर्वान् शत्रून् खादय खादय मारय मारय घातय घातय ॐ ह्रीं फट् स्वाहा ॐ भ्रामरि स्तम्भिनि देवि क्षोभिणि मोहनी तथा संहारिणि द्राविणि च जृम्भणि रौद्ररूपिणी इत्यष्टौ शक्तयो देवि शत्रुपक्षे नियोजताः धारयेत् कण्ठदेशे च सर्वशत्रुविनाशिनि ॐ ह्रीं भ्रामरी सर्वशत्रून् भ्रामय भ्रामय ॐ ह्रीं स्वाहा ॐ ह्रीं स्तम्भिनि मम शत्रूं स्तम्भय स्तम्भय ॐ ह्रीं स्वाहा ॐ ह्रीं क्षोभिणि मम शत्रून् क्षोभय क्षोभय ॐ ह्रीं स्वाहा ॐ ह्रीं मोहिनी मम शत्रून् मोहय मोहय ॐ ह्रीं स्वाहा ॐ ह्रीं संहारिणी मम शत्रून् संहारय संहारय ॐ ह्रीं स्वाहा ॐ ह्रीं द्राविणी मम शत्रुं द्रावय द्रावय ॐ ह्रीं स्वाहा ॐ ह्रीं जृम्भणि मम शत्रुं जृम्भय जृम्भय ॐ ह्रीं स्वाहा ॐ ह्रीं रौद्री मम शत्रून् सन्तापय सन्तापय ॐ ह्रीं स्वाहा इति श्रीरुद्रयामले शिवपार्वतीसंवादे बगलप्रत्यङ्गिराकवचं सम्पूर्णम्